ॐ श्री हरये नमः। अथ श्रीमन्नारायणीये द्वितीयदशकं रूपमाधुर्यं भक्तिमहत्त्वं वर्णनम्। सूर्यस्पर्धिकिरीटम् ऊर्ध्वतिलक प्रोद्भासि फालान्तरं कारुण्याकुलनेत्रम् आर्द्रहसितोल्लासं सुनासापुटं गण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत्कौस्तुभं त्वद्रूपं वनमाल्यहारपटल श्रीवत्सदीप्रं भजे। केयूराङ्गद कङ्कणोत्तम महारत्नाङ्गुलीयाङ्कित श्रीमद्बाहु चतुष्क सङ्गतगदा शङ्खारिपङ्केरुहां काञ्चित् काञ्चन काञ्चिलाञ्छित लसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्तिच्छिदम्। यत्रैलोक्य महीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्ति निधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपम् आश्चर्यतोऽपि आश्चर्यं भुवने न कस्य कुतुकं पुष्णाति विष्णो विभो। तत्तादृङ् मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरं नास्ते स्वभक्तेष्वपि तेनास्या बत कष्टम् अच्युतविभो त्वद्रूपमानोज्ञक प्रेमस्थैर्यमयात् अचापलबलाच्चापल्यवार्तोदभूत्। लक्ष्मीस्तावक रामणीयक हृतैवेयं परेष्वस्थिरेति अस्मिन् अन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते। ये त्वध्यान गुणानुकीर्तन रसासक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयित प्रस्तावदत्तादरा। एवं भूत मनोज्ञता नवसुधा निष्यन्दसन्दोहनं त्वद्रूपं परचिद्रसायनमयं चेतोहरं शृण्वतां सद्यः प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकं व्यासिञ्चत्यपि शीतबाष्पविसरैः आनन्दमूर्च्छोद्भवैः। एवं भूततया हि भक्त्यभिहितो योगः स योगद्वयात् कर्मज्ञानमयात् भृशोत्तमतरो योगीश्वरैर्गीयते। सौन्दर्यैकरसात्मके त्वयि खलु प्रेमप्रकर्षात्मिका भक्तिर्निःश्रमं एव विश्वपुरुषैः लभ्या रमावल्लभ। निष्कामं नियतस्वधर्मचरणं यत्कर्म योगाभिधं तद्दूरेत्यफलं यदौपनिषद ज्ञानोपलभ्यं पुनः तत्तु अव्यक्ततया सुदुर्गमतरं चित्तस्य तस्मात् विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसी श्रेयसी। अत्यायासकराणि कर्मपटलानि आचर्य निर्यन्मलाः बोधे भक्तिपथे अथवाप्युचितताम् आयान्ति किं तावता। क्लिष्ट्वा तर्कपथे परं तव वपुः ब्रह्माख्यमन्ये पुनः चित्तार्द्रत्वं मृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः। त्वद्भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीम् अक्लेशतस्तन्वती। सद्यः सिद्धिकरी जयत्ययि विभो सैवास्तु मे त्वत्पद प्रेमप्रौढि रसार्द्रता धृततरं वातालयाधीश्वर। ॐ श्री हरये नमः। अथ श्रीमन्नारायणीये द्वितीयदशकं समाप्तम्।